महापादोष विश्वाभूतानि त्रिपादश्यावृतं दिवि त्रिपादोर्ध्व उदयत्पुरुषः पादोषेह भवत् पुनः ततोऽभ्युखं विग्रामशासनारसने अभि ततो विराट जायत विराजो अधिपूरुषः स जातो अत्यर्यतवशाद्भूमिमधो पुरः तस्माद्ज्ञातृबहुतः संहृतं मृखदाज्यं वा पशुस्तांसक्रे वायव्यानारण्या ग्राम्यांसजे तस्माद्ज्ञातृबहुतरिचः शामानि जनिरे छन्दागुंसि निरे तस्माद्यजुस्तस्मादजायत गणपत्यादि दुर्गां देवताभ्यो नमः। पाद्योपाद्यं हस्त्योर्घ्यं मुखे आचमनीयं सर्वाङ्गस्नानीयजलं समर्पयामि। पञ्चास्नापयेत। पंचांग स्नान करवाएंगे। ओम पञ्चनद्याः सरस्वती मापीयन्ति स्रोतसः सरस्वती तु पञ्चधासु देशे भावस्सरिता। ॐ ऊर्क्षा मे शोधृता च मे पायश्च मे रसश्च मे घृताञ्च मे मधु च मे शगधिश्च मे शपीतिश्च मे क्रगिश्च मे वृष्टिश्च मे चैत्रं च भओदिविद्यं च मे जज्ञेन कल्पन्तां माम्। ॐ भूर्भुवस्सुवः दुर्गान्तदेवताभ्यो नमः। मृत्पञ्चां स्नानं समर्पयामि। पञ्चां स्नानान्ते पुनः गन्धोदक्षिणापै चंदन वाले जल से स्नान करवाएंगे। ॐ त्वां गन्धर्वा अघलं स्वामिन्द्र स्वां बृहस्पतिः त्वामोखधे सोमो राजा विद्वान्यक्ष्मा दामस्यत गन्धद्वारान् दुराधर्षां नित्यपुष्टां करेशनीम् ईश्वरीं सर्वभूतानां तामिहो बह्वे श्रियम्। ॐ भूर्भुवस्सुवः गणपत्यादि दुर्गां देवताभ्यो नमः। महालक्ष्मी नमः। गन्धोदक्षिणानान्ते पुनः शुद्धोदक शुद्धात्मनीयजलं समर्पयामि। ॐ तैलोदक्षिणापयेत। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनां वा उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात्। ॐ भूर्भुवस्सुवः गणपत्याय दुर्गां देवताभ्यो नमः। शुद्धोदक्षिणानान्ते तैलोदक्षिणानं समर्पयामि। तैलोदक्षिणानान्ते पुनः शुद्धोदक शुद्धाचमनीयजलं समर्पयामि। आपो हिष्ठा वयो भुवस्तान ऊर्जे दधातन महेरणाय चक्षसे। ॐ भूर्भुवस्सुवः गणपत्यादि दुर्गां देवताभ्यो नमः। ॐ शुद्धोदक शुद्धाचमनीयजलं समर्पयामि। तीर्थोदक्षिणापयेत। ॐ चेतीर्थानि प्रचरन्ति सृगा हस्तानि खङ्गिणः तेघाग्सहस्रयोजने मधन्वानि तन्वसि। तीर्थोदक्षिणानान्ते पूर्वपूजनान्ते गन्धो अक्षतपुष्पाणि समर्पयामि। गन्धाक्षतपुष्पाणि समर्पयामि। मनसा धूपं दीपं नैवेद्यं फलानि द्रव्यदक्षिणान् समर्पयामि। अनेन पूजनेन गणपत्या दुर्गां देव्याः प्रियन्तान्नम उत्तरे धनमाल्य बंधन पूर्व मस्तके निधाय। मस्तक से लगाइए। हस्तौ प्रक्षालयेत। छोड़ दीजिए। अभिषेकार्थे द्वितीय गंध अक्षतैः सम्पूज्य धारापात्राय नमः। ॐ चत्राधारा अनवेद मधुर्घृतस्य चजाः तादग्निर्वैश्वकर्मणः श्रुते वेखुनो दधत। ॐ धारापात्राय नमः। ॐ भद्रं कर्णे शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैः तुष्टुवागुंसस्तनूभिः व्यशेम देवहितं यदायुः। ॐ स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु। ॐ शान्तिः शान्तिः शान्तिः। ॐ नमस्ते गणपतये। त्वमेव प्रत्यक्षं तत्त्वमसि प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि। त्वं साक्षादात्वासि नित्यं ऋतं वच्मि सत्यं वच्मि। अवतु माम् अवभक्तारम् अवश्रोतारम् अवधातारम् अवधातारम् अवानुजानवशिष्यम् अवपश्चादात अवपुरस्तात् अवोत्तरादात् अवदक्षिणादात् अवचोर्ध्वादात् अवधरादात्। सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्योऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वं जगदिदं तत्त्वो जायते सर्वं जगदिदं तत्त्वस्तिष्ठते सर्वं जगदिदं दैनभेष्यते सर्वं जगदिदं दैवृत्तेति त्वं भूमिरावो नलो नलो नमः। त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वमवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थो नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वमिन्द्रस्त्वमग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवस्वरों गणादीन् पूर्वोच्चार्या वर्णादेस्तदनन्तरम् अनुस्वारपरतरः अर्धेन्दुरस्तं तारेण रुद्धं वेतत्तममनुस्वरूपं ककारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारस्यान्तरूपं बिन्दुरुत्तररूपं नादस्सन्धानं सगमिता सन्धेये शेषा गणेशविद्या गणगरसेन जलत गायत्री छन्दः श्रीमहागणपतिर्देवता ॐ गङ्गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात्। एकदन्तं चतुर्हस्तं वासं कुशधारिणं रतञ्जवरदं हस्ते बिभ्राणं मूषकध्वजम् रक्तं लम्बोदरं शौर्यकर्णकं रक्तवाश्यं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैशोजितं भक्तानुगम्भिरं दैवं जगत्कारणमच्युतं आविर्भूतं च सृष्ट्यादौ प्रकृते पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रमदपतये नमस्ते सुलम्बोदराय एकदन्ताय विघ्नविनाशने शिवसुताय श्रीमदमूर्तये नमः। ॐ महालक्ष्मी नमः। ॐ शक्तिमतितौनातुलन्तो यत्र धीरा मनसा वाचमकृता अत्राशकाय शख्यानि जानते भद्रैषां लक्ष्मीर्निहितादिवाची या शापदवासनस्थानुगणुते पद्मत्रायताक्षी गम्भीरावर्तनाभिस्तनमिताय शब्दवस्त्रोत्तरय्या लक्ष्मीर्दिग्वेगजेन्द्रैमणगणघटितैश्रामिदाहे मुकुम्भै नित्यं सा पद्महस्तावशतमं गृहे सर्वमाङ्गल्ययुक्ता सिद्धलक्ष्मीर्मोक्षलक्ष्मी जयलक्ष्मी सरस्वती श्रीलक्ष्मी वरलक्ष्मी शावशन्नां सर्वदा वराङ्कुशोवाचमेतमुद्राङ्करे वहन्तीं कमलासनस्थां बालार्कोटिप्रतिभां त्रिनेत्रां भजेऽहमाद्यां जगदीश्वरीं तां श्रीर्वर्चस्वमायुष्यमारोग्यमाविधाच्छोभमानं महीयते धनं धान्यं वशं बहुपुत्रलाभं शतसंवत्सरं दीर्घमायुः। अमृताभिषेको अस्तु अमृताभिषेकः। शेताक्षोरुणाय पशुपते करणायाम अवलिता रौद्रानभो रूपाः पार्जन्याः शुद्धवस्त्रेण सम्प्रोक्ष्य। ॐ गङ्गा सिन्धु सरस्वती जमुना गोदावरी नर्मदा कावेरी सरयू महेन्द्रतनया चर्मण्वती वेदिका क्षिप्रा वेद्रवती महाशरनदी ख्याता जया गण्डकी पूर्णा पूर्णजलै समुद्रसहिता कुर्या सदा मङ्गलम्। ॐ शुद्धोदकस्नानं समर्पयामि शुद्धवस्त्रेण सम्प्रोक्ष्य। भगवती राजराजेश्वरी महालक्ष्मी नमः। शुद्धवस्त्रेण सम्प्रोक्ष्य। ये जल आंखों में लगा दीजिए थोड़ा सा। वस्त्रं समर्पयामि। ॐ कुलाम्बिका कुलस्वामिन्ये नमः। वस्त्रोपवस्त्रं समर्पयामि। वस्त्रोपवस्त्रं समर्पयामि। वस्त्रो विश्रान्ते यज्ञोपवीतं यज्ञोपवीतं परमं पवित्रं प्रजापतेर्याशयं पुरस्तात् आयुष्यमग्रं प्रतिमुञ्च शुभ्रं यज्ञोपवीतं बलमस्तु तेजः। यज्ञोपवीतान्ते द्वि आचमनीय जलं समर्पयामि। 2 चम्मच जल छोड़ दीजिए। यज्ञोपवीतान्ते द्वि आचमनीय जलं समर्पयामि। गन्धचन्दनम्। गणं स्वामिन्द्र स्वां बृहस्पतिः त्वामौखदेशो वो राजा विद्वान् इक्ष्वादौच्यत गन्धद्वारान् दुरादर्शां नित्यपुष्टां गणेशणीम् ईश्वरीं सर्वभूतानां तामिहो बह्वे श्रियम्। ॐ कुङ्कुमं कामनादिव्यं कामिन्या कामशम्भुवं कुङ्कुमेनाचितो देव अतः शान्तिं प्रयच्छ मे। ॐ त्वां गन्धर्वा अघनं स्वामिन्द्र स्वां बृहस्पतिः त्वामोखदेशो वो राजा विद्वान् इक्ष्वादौचिता कुङ्कुमं विलेपयामि। कुङ्कुमान्ते अक्षन्नमे मदन्तश्च प्रिया अधोखदास्तोकत्स्वभानवो विप्रानविष्ठया मतिजोजार्विन्द्रते हरि अक्षदास्य सुरश्रेष्ठ कुङ्कुमाक्ता शोभिता मया निवेदिता भक्त्या गृहाण परमेश्वर। अक्षतान् समर्पयामि पुष्पाणि कुसुमालिकां च। औषधीः प्रतिमोद्वं कवदेः प्रशोवरेः अश्वा इव सत्वरीर्भिरुदः पारष्णवः। पुष्पाणि पुष्मालिकां च समर्पयामि। ॐ औषधीः प्रतिमोद्वं भवतीः प्रशोवरेः अश्वा इव सत्वरीर्भिरुदः पारष्णवः। पुष्पाणि पुष्माल। आप ये कैसे करते हैं? पहले बीच में से खिला ऐसे ऐसे ये तुरंत हो जाता है? हम लोग को टाइम लगता है और पंखुड़ी भी टूट जाती है कभी कभी। नहीं, ऐसे नहीं। अच्छा, ऐसे ऊपर से। खोल दिया ऐसे। तरुणमल्लिका कुन्दमालिति बकुलपङ्कजां नाम समुच्चये शततसूत्रतां भक्तिदो मया जनकगृह्यतां पुष्पमालिकाम्। पुष्पाणि पुष्मालिकां च समर्पयामि। भगवती राजराजेश्वरी महालक्ष्मी नमः। पुष्पाणि पुष्मालिकां च समर्पयामि। पुष्मालिकान्ते ॐ काण्डात् काण्डात् प्ररोहन्ते परुखः परुस्परि एवानो दुर्वे प्रतनुसहस्रेण शतेन च। दूर्वाङ्कुरान् समर्पयामि। ॐ त्रिदलं त्रिगुणाकारं त्रिनेत्रं च त्रिधायुधं त्रिजन्म पापसंहारम् एकबिल्वं शिवार्पणम्। भगवती राजराजेश्वरी महालक्ष्मी नमः। बिल्वपत्राणि समर्पयामि। ॐ कलशस्थवरुणाय नमः। बिल्वपत्राणि समर्पयामि। ॐ तुलसी हेमरूपाञ्च रत्नरूपाञ्च मञ्जरी भवमोक्षप्रदातुभ्यम् अर्पयामि हरिप्रिया। ॐ भूर्भुवस्व कलशेवं वरुणाय नमः। तुलसीपत्राणि समर्पयामि। ॐ भूर्भुवस्वः यन्त्रस्थदेवताभ्यो नमः। पुष्पं समर्पयामि। यन्त्रस्थदेवताभ्यो नमः। नानापरिमलद्रव्याणि अबीरञ्च गुलालञ्च चोवाचन्दनमेव च। अबीरेणार्चितो देव अतः शान्तिं प्रयच्छ मे। नानापरिमलद्रव्याणि समर्पयामि। सुगन्धतैलम्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृता। सुगन्धतैलं विलेपयामि। सुगन्धतैलान्ते धूपम्। आघ्रापयामि प्रत्यक्षदीपम्। ॐ अग्निर्ज्योतिर्ज्योतिरग्निः स्वाहा सूर्यो ज्योतिर्ज्योतिः सूर्यः स्वाहा अग्निर्वर्चो ज्योतिर्वर्चः स्वाहा सूर्यो वर्चो ज्योतिर्वर्चः स्वाहा ज्योतिः सूर्यः सूर्यो ज्योतिः स्वाहा। प्रत्यक्षदीपं दर्शयामि। धूपदीपान्ते आचमनीय समर्पयामि। हस्तौ प्रक्षाल्य देवान् पीठोपरि संस्थाप्य गणपति बप्पा मोरया। मंगलमूर्ति मोरया। बराबर है। हाँ एकदम। यामिनाभ्य आशीरन्तरिषगुं शेष्णोद्योः शमवर्धता पृथिव्यां भो वृदिशः श्रोत्रा तथा लोकान् अकल्पयन् नैवेद्यं पुरतो निधाय। ॐ तुलसीपत्रं निधाय जलेन सम्प्रोक्ष्य अमृतीकृत्य धेनवा अमृतीकृत्य ग्रासमुद्रां प्रदर्शयेत। 5 बार भोग लगाएंगे। ॐ प्राणाय स्वाहा, अपानाय स्वाहा, व्यानाय स्वाहा, उदानाय स्वाहा, समानाय स्वाहा। मध्ये मध्ये आचमनीय हस्प्रक्षालं मुखप्रक्षालमत्रापोषणं पूर्वापोषणं जलं समर्पयामि। एलालवंग पूगीफलादि फलों में हाथ लगाइए। ओम जाहा फले निर्जा अफला वाजा सुकणेः मुक्षुद्यते सल्ताम्बूलानि समर्पयामि। द्रव्यदक्षिणाञ्च। ॐ हिरण्यगर्भगर्भस्थं हेमबीजं विभावसौ अनन्तपुण्यफलदातः शान्तिं रक्ष मे। कृतायाः पूजायाः शान्तिपुण्यार्थे द्रव्यदक्षिणां समर्पयामि। द्रव्यदक्षिणान्ते प्रार्थयेत। हाथ जोड़ करके प्रार्थना करिए। प्रियाय लम्बोदराय सकलाय जगद्धिताय नागाननाय श्रुत्यग्निविभूषिताय गौरीसुताय गणनाथ नमो नमस्ते। या श्री स्वयं सुकृतिनां भवनेषु लक्ष्मी पापात्मनां कृतधियां हृदयेषु बुद्धि श्रद्धा शतां कुलजना प्रभवश लज्जा तां तां नताश्व परिपालय देवि विश्वम्। ॐ नमो नमस्ते स्फटिकप्रभाय सुश्वेतहाराय सुमङ्गलाय सुपाशहस्ताय जशासनाय जलाधिनाथाय नमो नमस्ते। अपनी कुलदेवी से प्रार्थना करेंगे। गौरी पद्मासती मेधा सावित्री विजया जया देवसेना सुधा स्वाहा मातरो लोकमातरा हृदय पुष्टि तथा तुष्टि आत्मनः कुलदेवता गणेशेनादिका हेता वृद्ध्या पूज्या च षोडशा कुलाम्बिका कुलस्वामिन्ये नमः। नवग्रहों से प्रार्थना करेंगे। ब्रह्मा मुरारी त्रिपुरान्धकारे भानो शशि भूमिषुतो बुधश्च गुरुश्च शुक्र शनिराहुकेतवा सर्वे ग्रहा शान्तिकरा भवन्तु। सूर्याय नवग्रह मंडल देवताभ्यो नमः। यन्त्रस्य देवताभ्यो नमः। ध्यायेत प्रार्थयेत। ॐ या सा पद्मासनस्था विलगणश्रीपतिपत्रायताक्षी गम्भीरावर्तना विस्तनप्रणमिता शुभ्रवस्त्रोत्तरेया लक्ष्मी दिव्ये गजेन्द्रे मणिगणखचिते स्नाविता हेमकुम्भे नित्यं सा पद्महस्ता वसतु मम गृहे सर्वमाङ्गल्ययुक्ता सिद्धलक्ष्मीर्मोक्षलक्ष्मी जयलक्ष्मी सरस्वती श्रीलक्ष्मी वरलक्ष्मी च प्रसन्ना सर्वदा। ॐ यन्त्रस्य देवताभ्यो नमः। प्रार्थना नमस्कारान् समर्पयामि। माता रानी से प्रार्थना करेंगे। ॐ विद्युद्दामशमप्रभां भगवते स्कन्धस्थितां भीषणां कन्याभीकरबालकेन विलसरस्ताविरासेवितां हस्ते शक्रगदाशिखेट विशिखां शापं गुणं तर्जनीं बिभ्राणामनिलात्मिकां शशिधरां दुर्गां त्रिनेत्रां भजे। भगवते महाकाली महालक्ष्मी महासरस्वती स्वरूपिणी त्रिगुणात्मिका जगदम्बिका दुर्गा देव्यै नमः। प्रार्थना नमस्कारान् समर्पयामि। कुलम्बे माते की जय। जयकारा शेरावाली बोल सच्चे दरबार की जय। हस्ते जलमादाय अनेन कृतेन पूजनेन अर्चनेन वंदनेन गणपत्याय दुर्गां देव्याः प्रियन्तान् नमः। जयन्तीं पूजयेताम्। ओम जयन्ते मंगला काली भद्रकाली कपालिनी दुर्गा क्षमा शिवा धात्री स्वाहा सुधा नमोस्ते। ओम जयन्ते नमः। सकलोपचारार्थे गंध अक्षत पुष्पाणि समर्पयामि नमस्करोमि। सिद्धिदाय कृष्णाय गोविन्दाय नमो नमः। विप्रप्रसादात् धरणीधरोऽहं विप्रप्रसादात् कमलावरोऽहं विप्रप्रसादात् अजिताजितोऽहं विप्रप्रसादात् मम नाम नामम्। ॐ प्रार्थनावृनमस्कारान् समर्पयामि। हस्ते जलमादाय अनेन कृतेन पूजनेन गणपत्यादि दुर्गान् देवताभ्यः प्रियन्तान् नमः।